चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतरातुलतण्डुवर्धनः इन्द्रकर्मा महाकर्मा मृतकर्मा मृतागमः पूर्ववस्तुलरः सुन्दो रत्ननाभः सुलोचनः आर्को वादनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववाहननायकः महारथो महाकर्तो महाभूतो महावीर्यः कुन्दरकुन्दः पर्जन्यो पावनो निलः अमृतांशो अमृतोऽमुः सर्वज्ञः सर्वतोमुखः सुलभः सुमतसिद्धः शत्रुजिक्षत्रतापनः न्यग्रोधो दुङ्गरो शास्त्रशार्णूरान्ध्रनिशोधनः सहस्राक्षी सप्तजिह्वा सप्तैका सप्तवाहनः अमोकीर्णो सिद्धो भयकृद्भयनाशनः अणुर्भद्रशत्रुलो गुणकृन्निर्गुणो महः अखिलस्वरुदस्वास्य प्राग्वंशो वंशवर्धनः भारभृतयो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो रमयितागमः अपराजितः सर्वसमो नियन्ता नियमो नमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाः प्रियप्रकृतिवर्धनः विहाय सकलज्योतिर्सुरविलोचनः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो कुलभुक्ता सुपदो नैकतो प्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलव्ययः स्वस्ति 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 दक्षिणः अरौद्रं कुण्डली चक्री विक्रम योगिशशासनः शब्दादिः शब्दसः शशिरः शर्वरीकरः आक्रोधपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयावहः शतन्द्रश्लोकवीरात्मा विदिशो व्यादिशो दिशः अनादिभूतो लक्ष्मी सुवीरो रुचिराङ्गजः जन्मोदरजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः पूर्वजः सत्पदाचारः प्राणदः प्रणवपणः प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्युजराधिपः भूर्भुवस्वस्तरस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभृत्यज्ञसाधनः यज्ञाङ्गकृत्यज्ञमन्नमन्नादरेव च आत्मयोनिस्वयं जातो वैकानः सामगायनः देवकीनन्दनस्रष्टा क्षितिशपापनाशनः शङ्खभृङ्गनन्दकी चक्री शाङ्गदन्वागदाधरः रणाङ्गपाणिलक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणाय ॐ नमः इति वनमालीयधीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ॐ नमः इति श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमालीयधीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्यं नरं चैवं नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये व्यासं वसिष्ठनप्तारं शक्ते पौषमकल्मषं पराशरात्मजं वन्दे सुखदातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे
एवं परायणं सुवन्तं तं तमर्चन्तं प्राप्नुयुर्मानवः शुभम् को सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीकृष्णोवाच जगत्प्रभो देवदेवमनन्तं पुरुषोत्तमं सुवर्णामसहस्रेण पुरुषः सततोदितः तमेव चार्चयामित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुवर्णमस्यं च यजमानस्तमेव च अनादिजनं विष्णुं सर्वलोकमहेश्वरः लोकाध्यक्षस्तु वन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महाभूतं सर्वभूतोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं परमं यो महातेजः परमं यो महातपः परमं यो महाब्रह्म परमं यः परायणं पवित्राणां पवित्रां यो मङ्गलानां च मङ्गलम् दैवतां देवतानां च भूतानां यो व्यक्तिना यतः सर्वाणि भूतानि भवन्त्यादिवगमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षे तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणुतापयापरम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषभिर्परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामावृतयन्तस्य साङ्गत्यविनिरुध्यते विष्णुं कृष्णं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यानं नमामि पुरुषोत्तमम् अस्य श्रीविष्णुनाम सहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुर्विघ्नः देवकीनन्दनः सत्येति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शन्तपुर्नन्दकी शक्तिचकीरकम् शारदकन्मकदानल इत्यर्थम् रथाङ्गपाणिरक्षोभ्यतिनेत्रम् निसामः सामकः सामेति कवचम् आनन्दः परब्रह्मेति योनिः ऋतुः इति द्विपन्द्रः श्रीविश्वरूप इति ध्यानम् श्रीवान् विष्णुप्रीत्यर्थे सहस्रनामके विनियोगः ध्यानम् श्रीयोगं तत्प्रदेशे शुचिमणिविलसत्स्वैकटे मौक्तिकानां मालाकृतास्तनस्तस्फटिकमणिः
शान्तं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् भूताय भूते अनेकरूपरूपाय विष्णवे प्रभविष्णवे चक्रं शकैककुण्डलं सवीतभद्रं सहस्रीरुणेक्षणं सहारवक्षस्थलशोभिभूतं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अमृतश्यामायताक्षमलन्नुतं गङ्गाननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां दलितं कृष्णमाश्रये विश्वं विष्णुवशतारो भूतभव्यपवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षर एव च योगो योगविदान्येता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् एष वः पुरुषोत्तमः सर्वः सर्वस्यस्तानुर्भूतादिरजयः सम्भवो भावनो भक्तः प्रभवः प्रभुरीश्वरः स्वयंभो शम्भुरादित्यः पुष्कराक्षो महासनः अनादिजनो दाता विधाता दातरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो हरप्रभुः विश्वकर्मा मनुष्यश्च कविष्ठस्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदक्षिणः प्रभूतस्थितकुधामा पवित्रं मङ्गलकरम् ईशानः प्राणदः प्राणो ज्येष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी वन्दे मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श मृगण्यः सुरात्मवान् सुरेशं शरणं शर्म ईश्वरेतः प्रजाभवः आसंवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अधः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरक्षणः वृषा कपिरमेयात्मा सर्वयोगाभिरक्षणः वसुर्वसुमनः सत्यः महात्मा संहितस्तमः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाङ्कुलिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिसुतिष्ठवः अमृतः शाश्वतः स्थाणुर्वरारोहो महामतः सर्वगः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदम्यङ्गो वेदाङ्गो वेदवित्तविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहो चतुर्दक्षो चतुर्भुजः विष्णुर्भोजनभोक्तः सहिष्णुर्जगदाजिनः अनघो विजयो जेता विश्वयोनिर्वसु उपेन्द्रो वामनः प्रांशुर्नमोऽधुशिरोचितः हरीन्द्रः सङ्ग्रहः सर्गो दुरात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरमाधवो मनो अतीन्द्रियो महामायो महास्तामो महाबलः महाबुद्धिर्महावीर्यं महाशक्तिर्महाद्युतिः अनिर्देशविभो श्रीमान् नमेयात्मा महादिव्यो महेश्वासः महीभक्तः श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविलाम्बतिः मरीचित्तमनोहंसः सुवर्णभुजगोत्तमः हिरण्यनाभः सुतः पद्मनाभः प्रजापतिः अमृतः सर्वदुष्टिमान् सञ्जातः सन्धिमान् स्थिरः अतो दुर्मः
दुरतमो राम सत्य पराक्रम निमिषो निमिषस्कर्ति वाचस्पतिर्नारति अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धं व्यात्मा सहस्राक्षः सर्वसर्वान् आवर्तनो निवृत्तात्मा संवृतः संभ्रमध्वनः आसंवत्सरो वह्निरन्यो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मो नरः असंख्येयो प्रमेयात्मा विशिष्टकृत्युतिः सिद्धार्थी सिद्धिसत्कर्म सिद्धिसाधनः वृषाली वृषभो विष्णु वृषभर्गो वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुमुचो दुर्धरो वाग्मी महेन्द्रो वसुरो वसुः नैकरूपा बृहद्रूपा विविष्टप्रकाशनः ओजस्तेजो द्विजरः प्रकाशात्मा प्रतापनः रुद्रः स्पष्टाक्षरो मन्त्रश्चक्रासुभास्करः अमृतांशोद्भवो भानुक्षणबिन्दुसुरेश्वरः औषधक्षरदस्येकसत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगाबद्धो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रहिरन्तरिः इष्टो विशिष्टशिष्टेष्टैः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिरञ्जनः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो भरतो वायुवाहनः वासुदेवो प्रभद्वानुर्वायुदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्येश्वरः अनुकूलस्य तावतो पत्नी पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भशरीरभृत् मानवीरुद्धो वृद्धात्मा मोक्षो गरुडध्वजः अतुलक्षणभो भीमा समयज्ञो हविर्बलिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् सवितिञ्जयः विविशरो रोहितो मार्गो हेतुर्दामोदरस्तः मणिधरो महाभागो वेगवान् विनाशनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता कानो गुणः व्यवसायो व्यवस्थानः स्थानस्थानलो ध्रुवः प्रणयि परमन्मष्टः पुष्टं पुष्टस्वेषणः रामो विरामो विजयो मार्गो नेयो नयो नयः वीरः शतविमलः श्रेष्ठो धर्मो धर्मविरुद्धमः परिपूर्णः पुरुषः प्राणः प्राणः प्रणवः पृथुः हिरण्यगर्भशतकृत्नो प्राप्तो वायुरथोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो रक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुप्रमाणं गीतमव्ययः आर्तो नक्तो महाघोषो महाभोगो महागणः अनिर्घण्टस्तविष्टो भूधर्मयूपो महामगः नक्षत्रनेमि नक्षत्री क्षमः श्यामः समीहः यज्ञो यज्ञो महेशश्च प्रसक्त
यो महानभस्वाभावो जितामित्रप्रमोदनः आनन्दो नन्दनो सत्यधर्मत्रिविक्रमः महर्षिकव्याचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीलतादर्शो महाशृङ्गो मृदात्मकः महाबलवो गोविन्दो सुषेण कनकाङ्कलिः दुर्गो कपिलो गहनो बुद्धश्चक्रगदाधरः मेधस्साङ्गो कृष्णो दृढसङ्कर्षणोऽसुरः वरुणो वारुणो वृषः पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली अलायुरा आदित्यो ज्योतिरादित्यः सविष्णुर्गणितमः सुरङ्गाकण्ठपरशुर्दारुणो द्रविणप्रदः दिवस्वः सर्वभृत्यासो वाचस्पतिर्योनितः त्रिशामस्सामगस्सामः निर्वाणं वेदनमिषत् संज्ञासकृतमशान्तो विज्ञाशान्तिपरायणः शुभाङ्गशान्तिरस्कृतः मुनिरपरेणः गोविन्दो गोविन्दोक्ता वृषभाक्षो वृषप्रियः अनिर्वैर्वृत्तात्मा सत्येन्द्रक्षेम पृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीमती श्रीमताम्बरः श्रीगणश्रीकरश्रीयः श्रीधरश्रीकरश्रेयः श्रीमातो भद्रयाशयः स्वक्षस्वङ्गश्चतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिह्नसंज्ञयः उदीर्णसदतशरुरनीन्द्रशाश्वतस्थिरः भूषयो भूषणो भूतिर्विलोकशोभनाशनः अर्चिस्मरक्षितः पुंसो विशुद्धात्मा विशोधनः अनिरुद्धो प्रत्यतः प्रद्युम्नो वितरिक्रमः कारणेमि आर्वीरः शौरिशूरगणेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केश्याहरिः कामदेवः कामपालः कामी कान्तकुलागमः अनिर्देशो विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मभृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाब्रह्मो महाकर्म महादेयो महायगः महाधर्म महायज्ञ महायज्ञो महाहविः सम्यक्तमप्रियस्तोत्रं सुरिस्तोतारणप्रियः पूर्णं पुरोहितः पुण्यकीर्तनाय मनोरवस्तिरकरो वसुवेदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्मनुनामहिः सत्तति सत्कृति सत्ता सत्पूति सत्परायणः सूरसेनायुधशेषः सन्निवासः सुयामनः भूतवासो वासुदेवः सर्वासुनिलयो नरः तत्महादत्सभो दुर्गा दुर्जयो नामराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकः समभक्तिं यत्तत्पदमनुत्तमम् लोकबन्धो लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गशङ्कराङ्गलिः धीराविषमशून्या वृथा धीरचलतः महानिमानदो मान्यो लोकस्वामी त्रिलोककृत् सुवेदामेतदो धन्यः सत्यमेतादराधरः एतो वृषो त्रिजगतः सर्वशस्त्रभ्रः
सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूता महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो सर्वभूतज्ञः सर्वतोमुखः सुलभः सुहृतस्सिद्ध्यश्चक्रविच्चकृतापनः न्यक्रोधो धूम्रदोषः चाणूराचरिशूदनः सहस्राक्षिः सप्तजीवः सप्तैरा सप्तवाहनः अमूर्तिगणदोषिन्द्रो भयवृद्वयनाशनः अहजनसदृशस्वांशो प्रावंशो वंशवर्धनः भारवृत्कलितो योगी योगीशः सर्वकामलः आश्रमश्रमणः श्यामा सुवर्णो वायुवाहनः गणोधरो गण्डो लवैकातमः अपराजितः सर्वसमोर्यन्तो नियमो यमः सत्त्ववान् सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाधारः प्रियप्रभुविवर्धनः दिवाय सर्वयोगिः सुरभिर्भुवो रविर्योगनः सूर्यः प्रकाशयोषणः अनन्तो गुणभोक्ता सुरोनैकदोग्गजः अनिर्विण्णः सदामश्रीलोकाधिष्ठानमुद्रः सनातनसनातनः अखिलप्रविरव्ययः स्वस्तिः स्वस्तिः स्वस्तिर्दक्षिणः आदौ जयपुण्डली शक्तिः विष्णुयोगिनः शब्दादिकः शब्दशः शरीरः अक्रोरक्तेन लोकस्थो दक्षिणक्षमिनाम्बरः विद्वत्तमाविदवयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्टिजः हर्म्यो दुःस्वप्ननाशनः वीरारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तनिर्जितमन्यभयापः चतुराशोकवीरात्मा विदितो व्यांशो दिशः अनादिपूर्वो जगति सुविरो रुद्राङ्गदः जननो जनधर्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः पूर्वकस्तराधारः प्राणदः प्राणवहनः प्रधानं प्राणनिलयं प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्युजरादिरः पूर्ववस्त्रं सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञकृत्यज्ञकृत्यग्नि यज्ञभुज्यज्ञसाधनः अन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैवानः सामगायनः देवकीनन्दनः शिरीषः पावनाशनः शतमकरुणन्दरी शक्तिः सार्धगन्धवदाधरः कलाकपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो मम इति
तस्य प्रवृत्तिः ऋषयोगितरो देव महाभूतानि धातवः जङ्गमं चेतं जगन्नारायणोद्भवम् योगज्ञानं तथा साङ्ख्यं विद्या शिल्पानि कर्म च वेदशास्त्राणि विज्ञानं वेदः सर्वं जनार्दनम् एको त्रिलोकाद्यभूतात्मा पुंते विश्वभूयः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं जगतं प्रभुमव्ययं वदन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसोत्तमः भक्तानां भक्तानां दाता भवजनार्दनः श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोत्रमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नमः इति व्यास उवाच वासुनाथ वासुदेवस्य वासितं येन तद्वयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्युवाच येनो कायेन लघुना विष्णुं नाम सहस्रकम् पठ्यते पण्डितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमो स्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताविषण्णाशिथिरास्तपीताम्बोरेषु चव्यादिषु वर्तमानः सङ्कीर्तनारायण शब्दमात्रं विमुक्तदुःखासुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि सहनो भुनक्तु सावीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ अतः पुरुषो वै नारायणो कामयत प्रशान्तु जयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि कम्मयं ज्योतिरापपृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते सर्वसर्वाणि चन्दागुंसि नारायणादेवा समुत्पद्यन्ते
व्याख्यातो शुद्धो देवैको नारायणः तद्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति विष्णुरेव भवति ॐ विद्यादेव्याः नमः पश्चात् नारायणायेति उपनिषत् ॐ इत्येकाक्षरं नमः इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायण साक्षाक्षरं पदं यो वै नारायण साक्षाक्षरं पदमध्येति अदपग्रव सर्वमायुरेति विन्दते प्राजापत्यं रायस्कोशं बहुपत्यं ततो मृतत्वमश्नुते ततो मृतत्वमश्नुतैः य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकदा सर्ववर्तद्वैतबोधमिति यमुत्वामुच्यते योगी जन्मसंसारबन्धना ॐ नमो नारायणाय मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तैरं परं पुण्डरीकं विज्ञानगणं तस्मादुजह्रामश्रावणं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनं सर्वभूतस्थमेकं नारायणं कारणरूपमकारब्रह्मो एतद्गर्भशिरो यो दीपे प्रातरदीयानो रागितपापन्नाशयति सायमनीयानो दिवसकृतं पापन्नाशयति सर्ववेदपारायणं पुण्यं भवते नारायण सायुज्ञमवाप्नोति नारायण सायुज्ञमवाप्नोति य एवं वेद इत्युपनिषत् ॐ शान्ति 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 शम्भुकुमार गौरीतनया शम्भुकुमार गौरीतनया गजानना सरया जय जय गजानना सरया वरद गणेशा दुरित विनाशा
रघुवीरा रामचंद्र रघुवीरा
शांति शांति। ओम साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ओम साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ओम साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ओम शांति शांति शांति। ओम ब्रह्मार्पणं ब्रह्मार्पणं ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिनः। अहं वैश्वानरो भूत्वा प्राणिनां प्रेरमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। ॐ शान्ति शान्ति शान्ति। ओम जय